शत्राजितस्त्वमत लुब्धवदर्कलब्धं दिव्यं चमन्तकमणिं भगवन्न याचीः तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयिरतां चलतो वि अदत्तं तं तुभ्यं मणिवरमनेन अल्पमनसा प्रसेनः तद्भ्राथा गलभुवि वहन् प्राप अहन्नेनं सिंहो मणिमहसि मां सभ्रमवशात् कपीन्द्रः तं हत्वा मणिमपि च बालाय दधिवान् शशं सूसत्राजित गिरमनुजनहत्वाम मणिहरं जनानां पीयूषं भवति गुणीनां दोषकणिका तत सर्वज्ञोपि स्वजन सहितो मारगणपरह प्रसेनं तं दृष्ट्वा हरिमतिगतो भू कपिगुहां भवन्तम् अवितर्कयन् अतिवयाः स्वयं जाम्बवान् शरणं हि मां कैहरोद्धु इत्यालपन् विभो रघुपते हरे जय जय इत्यलं मुष्टिभिः चिरं तव समर्चनम् व्यदितभक्तचूडामणिः बुद्ध्वाथ तेन दत्तां नवरमणिं वरमणिं च परिगृह्णन् अनुगृह्णन्मुमागाः सपदि च सत्राजिते मणिं प्रादाः तदनुस खलु व्रीडालोल विलोलविलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनाः मणिं गहनाशयः प्रीडाकुलां रमयति त्वयि सध्यभा कौन्ते कथयाथ कुरून् प्रयाते हि गान्धिनेयकृतवर्मगिरा निपात्य सत्राजितं शतधनु मणिमाजहार शोकात् कुरूनुपगताम् अवलोक्यकां तां हत्वा दृतं शतधनुं समहर्षयस्तां रत्ने सशङ्क इव मैथिलगेहमेत्य रामोगदां समशिशिक्षत दार्तराष्ट्रम् अक्रूर एष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य योजहिंसाम् अक्रूरतो मणिमनारतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ती भक्तस्त्वयि सिरतरः स हि गान्धिनेयः तस्यैव काफतमतिः कतमीशजाता विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्तमाहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सूरतधरे विनिधाय तुष्ण भामाकुचांतरशयः पवनेश पाया यस्वेते यस्वेतेत भगवतः ईश्वरस्य विष्णोः वीर्याद्यम् रजनहरं सुमंगलंचा आख्यानम् भटति श्रनोति अनुस्मरे ദുഷ്കീർത്തിപ്പോയ ശിം നാരായണ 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 ನಾರಾಯಣ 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 ಶ್ರೀಕೃಷ್ಣಾರ್ಪಸ್ತು